श्रीनिवासः श्रीनिधि श्रीविभावनः रक्षसङ्गस्थिरानन्दो नन्दज्योतिगणेश्वरः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिजनः प्रद्युम्नो विक्रमः कालनेमिनिकावीरः शौरिः सुरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिवा हरिः कामदेवः कामबालः कामी कान्तकुलागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमा महाकर्म महातेजा मघोरगः महाक्रतुर्महायज्ञो महायज्ञो महाहरिः भव्यस्तवप्रियस्तोत्रम् दुधिस्तोत्रारणप्रियः पूर्णपूर्वैधा पुण्य पुण्यकीर्तिर्नामयः मनोजवस्थेतकरो वसुरेतावसप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहरिः सत्तदे सत्तदे सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवासस्य नमः भूतावासो वासुदेवः सर्वासुनिलयो नमः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् एकोनैकस्तवज्ञम् यत्तत्परमनत्तमम् सुवर्णवर्णो हेमाङ्गवराङ्गचन्दनान्ददी अमानीमानलो मान्यो लोकस्वामी येजो विजोजुदितरः सर्वशिष्टप्रदाम्बरः चतुर्मूर्ते चतुर्बाहो चतुर्व्यूहः चतुर्गतिः अमावर्तो नृतात्मा दुर्जयो दुरधिक्रमः वाङ्गलोकधारण्यस्तुतं दस्तन्दुवर्धनः भगवः सुन्दरः सुन्दोरत्नावः सुलोचनः सवर्णविन्दरक्षाभ्यः सर्वभागेश्वरेश्वरः सुवरक्कन्दरक्कन्दः पर्जन्यः पावनो नलः सुलभस्वदश्चित्तः शत्रुजित्यतुरावनः सहस्रातिः सप्तदिक्वः सप्तैधा सप्तवाहनः हरर्बृहद्गहस्तलभृभन्दिर्गणो महान् आरभृत्करितो योगी योगेशः सर्वकामदः धनुर्धरो धनुर्वेदो दण्डो दमहितादमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः विहाय जगिर्ज्योतिः पुरुषिर्हितभुद्भवो अनन्ताकृतभक्तोक्ता सुरसो नैकलोक्रजः सनातनः कविलः कविरव्ययः अरोत्रकुण्डले चक्रे एकं मातृदशासनः अक्रोरप्येजलो दक्षो दक्षिणक्षमिणाम्बरः उत्तारणो दुष्कृतिः पुण्यो दुष्स्वप्ननाशनः अनन्तरो भवनन्दस्ते जतमञ्जुर्वयावः अनादिर्भोर्भवो लक्ष्मी सुवीरोर्विरङ्गदः आधारनिलयो नादा पुष्पहासप्रजागरः प्रमाणं प्राणलय प्राणभृत् प्राणजीवनः भोर्भवस्वस्थरुस्तारः सविधा प्रपितामहः यज्ञवर्गज्ञ साधनः
सर्वप्रहरणायुधः श्री सर्वप्रहरणाय ओम नमः इति भुवनवाणी कवीचाङ्गी सङ्गी शक्ति चरन्तगी श्रीमान्नारायणो विष्णु वासुदेवो विरक्षतो भुवनवाणी कवीचाङ्गी सङ्गी प्राप्य धर्मम् अर्धार्थे चार्थमाप्नुयात् कामानवाप्नुयातामि प्रजार्थे चाप्नुयात् प्रजा भक्तिमान् यस्य होताय दुरित्यतमानदः सहस्रं वासुदेवस्य नाम्नामेव प्रकीर्तये यः प्राप्नोति विफलम् जाति प्राधान्यमेव च अजलां श्रीमाप्नोति श्रेयप्राप्यो जगत्तमम् अभयम् यदाप्नोति वीर्यम् तेजश्च विन्दते भवतरोगो दुरिमामरोपरानिलः रोगार्थमुच्यते रोगात् बद्धोमुच्येत बन्धनात् भयान्मुच्येत बीजस्थो मुच्येदापन्यापदः दुर्गान्निधितरच्चाशो पुरुषः पुरुषोत्तमम् सुवर्णामसहस्रेण नित्यं यत्र भक्तो धनुर्धरः सत्त्वस्वैर्जयो बोधिर्ध्रुवाधीतिर्मतिर्मम श्रीभगवानुवाच अनन्याच्छन्दयन्तो माम् ये जनाः पर्युपासते येषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विचिह्नाः घोरे जलव्याधिर्वर्तमानाः सङ्कीर्तनारायण शब्दमात्रं विमुक्तलोकाः सुखिनो भवन्तु आर्ता विचिह्नाः घोरे जलव्याधिर्वर्तमानाः सङ्कीर्तनारायण शब्दमात्रं विमुक्तलोकाः सुखिनो भवन्तु ओम अस्य श्रीरङ्गनाथस्तोत्रशतनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अरिष्टच्छन्दः भगवान् श्रीमहाविष्णुदेवता श्रीरङ्गसायीति बीजम् श्रीकान्तैशक्तिः श्रीपदिति कीलकम् मम समस्तपापनाशाब्दे श्रीरङ्गराजप्रसादसिद्ध्यर्थे जगे विनियोगः सौम्य उवाच श्रीरङ्गसायी श्रीकान्त श्रीपति येषं प्रभञ्जनकान्तो नन्दसूरनित्यमः चक्रवाणी शङ्करारी सारङ्गे कच्ची गदाधरः एवं विष्णोर्जलं नाम अष्टोत्तरमिहेरिदम् स्तोत्राणामुच्चमङ्गज्ञम् नामनस्तस्तवाभिधम् सर्वदा सर्वरोगज्ञं चिन्तितार्थफलप्रदम् बन्धुशेखम् महाराज गच्छ रङ्गस्थलम् सुमभाग्येन विष्णोच्छाच्चस्तदेव्या दुष्टो श्रीरङ्गनाथं त्वं हरिब्रह्मवाप्नुनिः पुरस्रहस्तारसिहादितीव्रम् दर्शनम् भास्करकोटितुल्यम् दुरन्वितो प्राणविनाशि विष्णो शरणं प्रपद्ये विष्णोर्मुखोत्थानि अपूरितश्च विष्णो तदाहं शरणं प्रपद्ये रक्षोरुणानाम् कणिनोत्रकण्ठ चेदक्षरक्षोडितचित्रधारम् तन्मन्त्रं नाम हरे प्रसिद्धं तदाहं शरणं प्रपद्ये यज्ञानिनादश्रवणात्सुराणाम् चेदान्तनिर्भक्तभयानि सज्जः भवन्ति दैत्या शनिवानवर्षे सार्गं तदाहं शरणं प्रपद्ये इमौ गृहे पञ्चमहायुधानाम् स्तवम् पठेद्यो अर्जुनम् प्रभाते समस्तदुःखानि भयानि सद्यः नाराम् भीतिनाशनम् निषदाकारदण्डं तं रामचन्द्रं नमाम्यहम् नवक्तो दण्डहस्ताय सन्धे कृतसराय च खण्डितानिलदैत्याय रामाय फन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेदजे रघुनाथाय नाथाय सीताय पतये नमः रामाय रामभद्राय रामचन्द्राय वेदजे रघुनाथाय नाथाय सीताय पतये नमः अग्रदपृष्ठदश्चैव पार्श्वदश्च मघावलो आजन्मपूर्णधन्वानो रक्षेतां रामलक्ष्मणौ कवची गड्गे जापबाणतरो युवा कृतो नित्यं रामपादु लक्ष्मणः अच्युतानन्द गोविन्द नामोच्चारणबीजदात् पश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् अच्युतानन्द गोविन्द नामोच्चारणबीजदात् पश्यन्ति सकलारोगा सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यं मुद्रुच्छ भुजमुच्छते वेदाशास्त्रं परं नास्ति न दैवं देशमात्परम् शरीरे जठरे
देवोते व्याधिकृत्ये कलेवरे औषध विक्रम समरजुष्ट प्रविक्रम जय जय श्री सुदर्शन जय जय श्री सुदर्शन रजमुखालीर बन्धुर ऋतुमालिक धतुर विगतमाया परिष्कृत विविधमाला परिष्कृत शिरमहायन्द्र दन्त्रित विविधयागन्ध यन्त्रित जय जय श्री सुदर्शन जय जय श्री सुदर्शन अखिल संवत्सरक्षर विविध संवत्सरक्षर खडरचक्र प्रतिष्ठित सकल तत्व प्रतिष्ठित विविध संकल्प कल्पक विविध संकल्प कल्पक जय जय श्री सुदर्शन जय जय श्री सुदर्शन अमरनेत्रस्य हीमया सकल तेजस्वहीमय निरवलिस्वादु जन्मय निखिल सत्य जगन्मय अमित विश्वक्रियामय सर्व विश्वभयामय जय जय श्री सुदर्शन जय जय श्री सुदर्शन विरदष्टपद प्रबोधधारम् वेंकटनायक प्रणीतम् विनरेण मनोरथं प्रदाहन् कविताङ्कसिंहाय कल्याण गुणशालिने ॐ दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां वरान्तानां वीराविद्यदायकम् समस्तदेव संसेव्यं मणिमाध्यस्थसिद्धिदम् विमत्कबहुनोक्तेन देवी प्रत्यक्षदायकम् गोपीत्यादि वक्ष्यामि समाहितमनाशृणु अष्टात्तरजगश्चास्ता महालक्ष्मी सुदेवता निर्बीजं पदमैत्युक्तं शक्तिस्तपुवनेश्वरी गम्यादः करन्यादः सैज्यादिप्रकीर्तिरः वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् अस्ताभ्यामवयप्रदां मणिगणैर्नानाविधैर्भूषिताम् अट्टावेतवलप्रदां हरिहरब्रह्मादिभिः सेविताम् वासेपङ्कजसङ्गपद्मनिधिवियुक्तां सदा शक्तिभिः हरसिजनयने सरोजहस्ते धवलधरां गन्धमाल्यशोभे वल्लभे स्वतीर्थसाङ्गोपमभारिमग्ना शेषरुदे नमस्ते नारायण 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 ब्राह्मे मुहूर्ते परिभक्तभक्ति सर्वोच्च सर्वोत्तम विश्वरूप सदैल संसेवक रोगहस्ते नारायणाधीश नमो नमस्ते नारायण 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 बालान् स्वकीयां तव सन्निधाने दिव्याङ्गदानात् परिपालयन्ति सदा परिरक्ष पुराणरत्न संसेविकायास्तु नमो हरे ते नारायण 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 नारायण
उवाच पुरीशा पंचकार्यं अभिचाभिविजेत हरिस्वयन्तो नारायण नारायण